ततः प्रस्रवणं शैलं ते गत्वा चित्रगाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं युवराजं पुरस्कृत्य सुग्रीवम् अभिवाद्य च प्रवृत्तिमदसीताया प्रवक्तुमुपचक्रमु रावणान्तपुरे रोदं राक्षसीभिश्च दर्जनं रामे समनुरागं च यश्चायं समयकृतः ये ददाख्यान्ति ते सर्वे हरयो रामसन्निधौ वैदेहीमक्षतां श्रुत्वा रामस्तुत्तरमब्रवीत् क्व सीता वर्तते देवी कथं च मयि वर्तते एतन्मे सर्वमाख्याद वैदेहीं प्रति वानरः रामस्य गदितं श्रुत्वा हरयो रामसन्निधौ चोदयन्ती हनुमन्तं सीता वृत्तान्तगोवितं श्रुत्वा तु वचनं तेषां हनुमान् मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै तां दिशं प्रति उवाच वाक्यं वाग्यज्ञ सीताया दर्शनं यथा समुद्रं लङ्घयित्वाहं शतयोजनमायतम् अगच्छं जानकीं सीता मार्गमानोदिदृश्यया तत्र लङ्घेति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे तत्र दृष्टा मया सीता रावणान्तःपुरे सती सन्न्यस्य द्वयि जीवन्ति रामा राम मनोरथम्।